రాహుగ్రహానికి చెందిన గాయత్రి మంత్రం చదువుకుందాం. రాహు గాయత్రి. శీర్షరూపాయ విద్మహే వక్రః పంధాయ ధీమహి తన్నో రాహుః ప్రచోదయాత్. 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 శీర్షరూపాయ విద్మహే వక్రః
पंधाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः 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 पंधाय धीमहि तन्नो राहुः प्रचोदयात्।
शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः
प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि
तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः
वक्रपन्थाय धीमहि तन्नो राहुः प्रचोदयात्। शीर्षरूपाय विद्महे वक्रः पन्थाय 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 धीमहि तन्नो राहुः प्रचोदयात्।